वनम् अस्ति तत्र शशकः निवसति। शशकः शयनं करोति। पर्णपतति। शशकः भीतः भवति। शशकः धावति। शृगालः आगच्छति। शशकः वदति शृगालभ्रातः धावतु आकाशपतति। शशकः धावति। शृगालः अनुधावति। वानरः आगच्छति। शशकः वदति वानरभ्रातः धावतु आकाशः पतति। भीतः शशकः धावति। शृगालः धावति। वानरः अपि सह धावति। सिंहः आगच्छति। सिंहः वदति किमर्थं धावसि? शशकः वदति सिंहभ्रातः धावतु आकाश पतति। वदति आकाश पतति वा कुत्र पतति? शशकः गच्छति। सिंहः अपि सह गच्छति। शशकः वृक्षसमीपम् आगच्छति। सिंहः वदति कुत्र पतति आकाशः? शशकः किमपि न वदति।